श्री गुरुभ्यो नमः। हरि ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरि ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवौतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातभतया नो रुद्रमृडय। याते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः। यामिषुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरिधृतां कुरु माहि गुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असद। अद्यवोचदधिभक्ता प्रथमो देव्योऽभिषग अहीगुस्त सर्वाञ्जम्भयन् सर्वा आश्चयादुधान्यः। असौ व्यस्ताम्रो अरुण उत बभ्रुस्तु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै शागुं हेड ईमहे। असव्यो वसर्पथि नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्म्योर्जाम् यास्तदेहस्तैषवपराता भगवो वप। अवतत्यधनुस्वगुं सहस्राक्षसदेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भवा। विज्यन्धनुकपर्तिनो विशल्योपाणवागुम् उत अनेधन्नस्तेजव आभुरस्य निजङ्गतिः। याते हे धर्मे दुष्टमहस्त बभोवधे धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नाथाय दृष्टवे उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने। हरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो यजुस्तभारे अस्मन्निदेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्र नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो मन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रधरणाय जोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः शश्व्याय च फेन्याय च नमः सिगत्याय च प्रवाख्याय च। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात्।
शञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे समृच्च मे ज्ञात्रं च मे सुमोच्च मे व्रतोच्च मे श्रेयं च मे यश्चमृतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे देवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शरणं च मे शोषा च मे सुधिरं च मे ॐ जातवेदसे सुनपामसो ममराधि यतो निदहादिवेदः तनः परिषदु दुर्गानि विश्वानावे वसन्तं दुरिताध्यग्निः आमग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुधरसुधरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्ति दुर्गान् विश्वा ओश्च पृथिवी बहुलान उर्वे पवातोकायतनयाययोः विश्वाणिनो दुर्गः जातवेदुन्ननावादुरितादिवर्षे अग्ने त्रिवन्मनसा गणाणोः अस्माकं बोध्यविदातनूनाम् हृदनाजितकं सहमानमुग्रमग्निकं भवेम परमार्थतस्तात् परिषद दुर्गानि विश्वासा मध्येमोद्वरिताध्यग्ने रत्नोऽधिगमेभ्योऽध्वरेषु धनाद्वः दानभ्यश्चतस्ते वाञ्छाग्नेर्धनमं विप्रयस्वास्मभ्यं जलो भगमायजस्व ताभिर्दुष्टमहिजो निषिक्तं तमेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमपि सम्पदा नो वैष्णवें लोकहिमादयन्त आध्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् न कर्मणा न प्रजया धनेन त्यागेनैके मृधत्वमानषु परेण नागं निहितं गुहायां विप्रादधे तद्ययोभिषन्ति वेदान्तविज्ञानसनिश्चितार्था सन्न्यासयोगाध्यतयच्छुद्धतत्त्वा हे ब्रह्मलोके तु परान्तकाले परामृत परिमुच्यन्ति सर्वे साह्रम्यभावं परमेश्वबोधं यत्पुण्डरीकं पुरमध्यसघस्तम् तत्रापि सघ्रं गगनं विशोघस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं संविधां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशम्मयः दासोऽयमिति भावमत्वा क्षमस्व ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः श्री गणेश जय गणेश जय गुरुदेवा आई गणेश श्री गणेश जय गणेश जय गुरुदेवा आई गणेश श्री गणेश जय गणेश जय गुरुदेवा आई गणेश श्री गणेश जय गणेश जय गुरुदेवा
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare
శ్రీ హరి కృష్ణ నారాయణ గోపాల్ गोविंदम श्री वेंकटेश गोपाला
समस्तलोका सुखिनो भवन्तु। ॐ